त्वा गणपतिगं ववामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पत आनश्टन्वन्नोतिभिश्चितसादनम् नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तामग्निवर्णां तपसाद्वलन्तीं वैरोचिनीं कर्मफलेषु दुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसितरसे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणी नमोऽस्तु ते। ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात्। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ दासरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात्। श्री सीतालक्ष्मण भरत शत्रुघ्न हनुमः समेत रामचन्द्र परब्रह्मणे नमः। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं रतं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासजं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनं वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते स्थलम्भोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो ಆದಿತ್ಯಪ್ರಚೋದಯಾತ್. ಇದು ಶ್ರೀ ಚಂದ್ರಮೌಳೇಶ್ವರ ದೇವಸ್ಥಾನ ನೆಲಮಂಗಲ. ಸಾಂಗ್ರಹಣ್ಯೇಷ್ಟ್ಯಾಯತತೆ ಇಮಾಂ ಜನತಾಗಂ ಸಂಗೃಹ್ಣಾನೀತಿ ದ್ವಾದಶಾರತ್ನೇರಶನಾ ಭವತಿ. ದ್ವಾದಶಮಾಸಾ ಸಂವತ್ಸರಃ ಸಂವತ್ಸರಮೇವಾವರುಂಧೆ ಮೌಂಜೇ ಭವತಿ ಊರ್ಧ್ವೈ ಮುಂಜಾಃ ಊರ್ಜಮೇವಾವರುಂಧೆ. चित्तानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यैः. एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं रतं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं. ಶ್ರೀ ಚಂದ್ರಮೌಳೇಶ್ವರ ಸ್ವಾಮಿ ದೇವಸ್ಥಾನಂ ಪೇಟಬೀದಿ ನೆಲಮಂಗಲ. వీళ్ళు దేవస్థాన అర్చకుల దంపతులు.